शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। शरदिन्दुसमाकारे परं ब्रह्मस्वरूपिणी वासरपीठनिलये सरस्वती नमोऽस्तु ते। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गजवदना गणनाथानाथ गजवदना गणनाथानाथ गौरीवरतनया गुणालया गजवदना गणनाथानाथ विद्यादायक बुद्धिप्रदायक विद्यादायक बुद्धिप्रदायक सिद्धिविनायक हे शुभदायक सिद्धिविनायक हे शुभदायक गजवदना गणनाथानाथ ऐङ्कार ह्रीङ्कार रहस्ययुक्ता श्रीङ्कार गूढार्ध महाविभूत्या ओङ्कारमर्म प्रतिपादिनीभ्यां नमो नमः। श्रीगुरुपादुकाभ्यां नमो नमः। भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि जाता अपराधानां त्वमेव शरणं शिवे त्वमेव शरणं शिवे। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वाम् आराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलं वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुद्यैनं भजति भसितो धूलनविधिम्। अविद्यानां
अन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्द श्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवरहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभेत् अभिनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वाम् आराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनाम् अप्यन्तः प्रभवति मोहाय महताम् धनुः पौष्पमौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपा अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते वनत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणत शरच्चन्द्र वदना धनुर्भानान् पाशं श्रुणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमथितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्का निलया भजन्ते त्वां धन्याः कतिचन चिदानन्द लहरी महीमूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमद्युष्टवलयं
स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूल प्रकृतिभिः चतुश्चत्वारिंशद् वसुदलकलाश्र त्रिवलया त्रिरेखाभिः सार्धं तव शरणकोनाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकोत्सुक्यात् अमरललनायान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिश सायुज्य पदवी नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलश विस्रस्तसिचयाः हठात्त्रुट्यत्काञ्च्यो विगलितदुकूला युवतयः क्षितौ षट्पञ्चाशद्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टि चतुरधिकपञ्चाशदनिले दिवि द्विषत्रिंशन्मनसि च चतुष्षष्टिरिति ये मयूखास्तेषाम् अप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राणा स्फटिकघुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरेणाः फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सता रञ्जनममी सवित्रेभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः तनोच्चायाभिस्ते तरुणतरणी श्रीसरणिभिः दिवं सर्वामूर्वीम् अरुणिमनिमग्नां स्मरति यः भवन्त्यस्य त्रस्य ध्वनहरिणशालेन नयनाः सहोर्वश्यावश्याः कति कति न गीर्वाणा गणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो
हरार्थं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दु स्तनयुगा किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिला मूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषन्नां षण्णामपि उपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमाह्लादलहरी भवानी त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजित पदा त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीश स्थिरयति सदा पूर्वसर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्या क्षणचलितयोः ब्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहन मणिपीठस्य निकटे स्थिता ह्येते शश्वन् मुकुलितकरोत्तं समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सती त्वत्पतिरसौ जपो जल्पं शिल्पं सकलमपि मुद्रा विरचना जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणम् अशनाद्याहुतिविधिः प्रणामसंवेशः
सुखमखिलम् आत्मार्पणदृशा सपर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्या प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमखाद्या दिविशदः करालं यत्क्ष्वेलं कबलितवतः कालकलना न शम्भोः तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभभिदः कठोरे कोटीरे स्खलसि जहि जम्भारि मकुटं प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थानि तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः गृणिभिरनिमाद्याभिरभितो निषेवे नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्या त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्तत्सिद्धिः प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीत रदिदम् शिवशक्तिः कामः क्षितिरथरविः शीत किरणः स्मरोऽहं सह शक्रः तदनु च परामार हरयः अमीहृल्लेखाभिः स्तिसृभिः अवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामा वयवता स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ते त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधारा पुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषः शेषी त्वयम् उभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां नहि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभृषे तवाज्ञाचक्रस्थं
तपनशशिकोटि द्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम् अविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमाना व्यवसितां ययोः कान्त्या यान्त्याः शशिकिरणसारूप्य सरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत् संवेत् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्या परिणतिः यदा दत्ते दोषाद् गुणमखिलमद्भयः पय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं ताञ्च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तटीत्वन्तं शक्त्या तिमिरपरिपन्थे स्फुरणया स्फुरन्नानारत्नाभरण परिणधेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्